ॐ नमो नारायणाय। आकाश नगरीश सुप्रभातम्। उप्पिलियप्पन् सुप्रभातम्। उद्यत्कोटिदिवाकरेन्द्रुसुभगं पीताम्बारालङ्कृतम् नानाभूषणभूषितं नवगणश्यामं प्रसन्नाननं लावण्यां पुनिधिं निरस्तलवनं श्रीसङ्गसङ्क्राञ्चितं श्रीवैकुण्ठपुराधिपं सुबधनुं भूम्यापदिं संश्रये। मार्कण्डेय महातपः फलदया श्रीव्योम पुर्यां पुरा सङ्ख्याता परिणीय तत्र पुरीं त्यक्त्वा रसं सैन्धवम् भक्तानामभयप्रदा न निरता पुल्लारविन्देक्षणा सेयां पुष्यदो मङ्गलान्यनुदिनं सर्वाणि सर्वसंसखा। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरसार्दूला कर्तैवं दैवमानिकम्। उत्तिष्ठ उत्तिष्ठ सर्वे स उत्तिष्ठ धरणिपथे। उत्तिष्ठ प्रभुराधीश लोकानां मङ्गलं कुरु। तव सुप्रभातममलाय दीक्षणे भगवन्मृखण्डच्युतपुत्रि सोपने करुणामयैस्तयव कटाक्षतल्लजै अभिरक्षणो धरणि देवी तावकान्। मातर्महेश्वरि मृखण्डकुलातीर्णे स्वायितकान्तविभवे सरसिरुहाक्षी ध्वं जागृहे श्रुतिसुखस्तुतिगीतवाद्यै श्रीश्रीनिवासतयिते तव सुप्रभातम्। प्राप्चामुतेति दिशि दिवसे केवपानो विप्रास्वर्गमनिरता प्रणमन्ति सन्त्याम्। उत्तिष्ठ भूस्तन तडत्वय मत्यसुब्धा वैकुण्ठपुर्यतिपते तव सुप्रभातम्। भृङ्गाञ्जिधानि मधुवन्ति विगस्वराणि पुष्पाणि भूचयदु मर्चय मुपाहरन्तः। द्वारान्तिके विधिमुखा प्रतिभालयन्ते श्रीव्योमभक्त नमते तव सुप्रभातम्। केयं भवन्तमुपवीणयितुं प्रवृत्तान् कासारभूकले विरोधिमगच्छटारीन् द्वारे स्थितानुगृहाणसुभै कटाक्षैः आगासपत्तनपते तव सुप्रभातम्। वैकुण्ठनाथ इति चूरिनुदोऽसि शुद्धम् आनन्दमालय विमानमुदै रयंस्तते। नेत्राभिधे निखिलरक्षणचिन्तनैव दासान् विलोकय विभो तव सुप्रभातम्। क्षेत्रे मृगण्डसुतदिव्यद भस्संहृद्यै ध्वं सन्निधाय तुलसि विपिनेव दीर्णाम्। भूमिं प्रियामनघयां परिरभ्यशेषे बुद्ध्यैस्वभो सकदया तव सुप्रभातम्। भूतारदा मुपगतो जलतीर्थरेत्रीं प्राक्तुत्यधारहि भवान् किमु तत्क्षमेण भूतार एव सहितोऽत्र भुवः कुसान्त्रौ शान्तश्रमोऽनु भगवन् तव सुप्रभातम्। पुण्यं धवाधरणात् स्वर्णवं वनं सा ध्याज्यं बभूव लवणं परिणेतो मूर्वीं भव्ये क्षणेन भवतः कृतिनो भवेम स्वापं विभुञ्ज धरणीश्वर सुप्रभातम्। मुक्तामय मणिमय कनकस्वरूपो वैकुण्ठ दिव्यनगरी निलयो निजः स्वामी ते पञ्चविधमेष षडारिशूरी द्वामुत्कृणाति भगवन् तव सुप्रभातम्। श्रीनाथयामुनयतीन्द्रमुख महान्तः अहोरात्र पुष्करणिका विहिता वगाः दामान्ति किञ्चलिप्रुद प्रतिपालयन्ति द्वां सेवितुं श्रितजनै सग सन्निधत्ते। वेदान्तते सिगमणिर्गुणरत्नचिन्तो भक्त्योत्कृणन् अगडितं कडयन्त मत्र द्वां सेवितुं श्रितजन सग सन्निधत्ते। श्रीव्योमपुर्यधिपदे तव सुप्रभातम्। वैगानसेन विधिनार्चितपादपद्मा वैकुण्ठपुर्यधिपदे विनतार्तिहारिन् द्वद्वैस्वरूप्य विभवानुभवोत्सुखान्नः धन्यान् विदेहि तरणिप्रिय सुप्रभातम्। श्रेयो नितानमितमेव समस्तजन्तो इत्याशयं करुणया स्वपथारविन्दम् निर्दियस्य दर्शयसि भूमिपदे करेण त्वं दक्षिणेन भगवन् तव सुप्रभातम्। बत्वाञ्जलिं दुरितकृत्कदिरत्र केदी पार्श्वस्तया वसुधया कृपया नुयुक्तः एषेति दक्षिणकरेण पदारविन्दम् नैत्यं प्रदर्दयसि भूप्रिय सुप्रभातम्। मामास्कृतस्य सुमतेरति भीषणोऽभि संसारसागर इयान् भवन्तीति नूनं हस्तेन सुसयसि नादकडिस्ति तेन वामेन भूमिकमे तस्तव सुप्रभातम्। मत्विप्रयोगपरिकिन्न चडरारि शूरी संश्लेषदं गगन बत्तनमे तदाची हातुं तदेतदुचितं न कदा सनीति द्वं नित्यवासमिह वाञ्छसि सुप्रभातम्। आकाशदिव्यनगरे सा शुभां द्वितीयां मूर्तिं भजेय सततं दयतां भवान् मे। पश्चाद्भवं प्रतिभयं न हि कामयेति। आषष्ठदे कलिरिपुस्तव सुप्रभातम्। अल्पास्थिरं विदरदः बलमेश्वरान्तीन् नागं स्मरामि दिवि तेनुपवादि लिप्से। भूवल्लभेत्य कथयत्तव सन्निधाने षट्सूक्तिकारकविजित् तव सुप्रभातम्। कुसोक्षौ स्थितं तदनु जन्मजरामृतेश द्वद्विष्णुं देर्मुखरकां कपुरातिनाथ। इत्यप्यदा निजत साम्भवद समीपे भूम्यापदे कलेरिपुस्तव सुप्रभातम्। द्वं शेष दिव्यभुवने समयं विदाय प्राप्तौ पृथक्वनमिमितं जगतो विभूत्यै। व्याजो मृगण्डतनयस्य तपोवधारे तस्यासति स वसुधा तव सुप्रभातम्। निर्निद्रपद्मसुभगं नयनाम्बुजं ते वैकुण्ठसीमनि निषेव्य वियत्पुरेऽस्मिन्। नित्या सुषुदेषु शमामनुभूय तृप्ता नेत्रां विमुञ्च धरणीश्वर सुप्रभातम्। भाग्येन केन सन किङ्करतादिराज्यम् भक्ता जना भुवि भवत्कृपया प्रपन्ना भोगै समर्शयितुमीशा भवत्प्रदीक्षा भूमे स जागृहे विभो तव सुप्रभातम्। रूपेषु पञ्चसुभरं तव दिव्यमाद्यं व्यूहस्तथा विभवसंजमतान्तरं स अर्चेति देषु सरमे कृतिनो रमन्ते। एतान् विलोकय महेश्वर सुप्रभातम्। सुरीश्वरैर्बहुमते षड्गोपमोक्यै अष्टोत्तरे सति सदे भगवत्स्थलानां सौलभ्यमप्यधिकमत्र पुरे विदन्वन्। विक्ष्वपनः क्षितिपदे तव सुप्रभातम्। त्वत्सेवया तव गुणावलिकीर्तनेन त्वद्भुक्तभोगरस तस्पद नन्यभक्त्या कालं समस्तमिहन सबलं सिगीर्षन्। प्रीत्यावलोकय महेश्वर सुप्रभातम्। अप्राकृतं श्रुतिसतोक्तम कालकाल्यम् आनन्दचान्द्रमनघं परमं पदं तत् ध्यग्वागतस्त्वमवनेरवनायतेव सर्वहंसे स भगवन् तव सुप्रभातम्। शारीरकादिकरणत् रमिट प्रबन्ध दुक्ताप्तिनिर्मदनजैर्गुणदिव्य रत्नै वेदान्तदेशिक कुरुक्रति तां सुमालां गण्डे गुरुक्षितिपदे तव सुप्रभातम्। येलादि संस्कृत सुगन्धिनति जलाट्यै हैमैर्गडैर्निज शिरोविस्तृतैर्लचन्तः। द्वत्किङ्करास्तवतभिषेककृते समेता तानातिसावनिपते तव सुप्रभातम्। कालोचिता गुणनिते विविता सवर्या भक्त्या यतातिकरणं प्रविता तु कामा उत्तानमत्र भवत प्रतिभालयन्ति वैकुण्ठपुर्यधिपते तव सुप्रभातम्। त्वत्तोदिका पुरुषकारदया तरेत्री दुल्या द्वया सबलाताव लता धृताभ्याम् उक्ताकृतित्रय विशिष्टगृण्यो भेद वैकुण्ठपुर्यधिपते तव सुप्रभातम्। आगासभक्त नमते तव सुप्रभातम्। एदज्ञा प्रतिदिनं भवतः समीपे प्रातःपठन्तु सकलं शुभमाप्नुवन्तो त्वत्पादपद्मममतो भानरता भवन्तो। इति आगासनगरी स सुप्रभातं समाप्तम्। ॐ नमो नारायण।